वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत विभागे आचार्यः अस्मि। इदानीं लघुमञ्जूषायां धात्वर्थ निरूपणे पंचमः पाठ्यांशः मया अध्याप्यते। अयं पंचमः पाठ्यांशः मंजूषा ग्रंथे वस्तुतः साध्यत्वम् इति वाक्यादारभ्य धारणमाचष्टे इति तद्भाष्यकृतः इति वाक्यपर्यन्तं वर्तते इति भवद्भिः मनसि स्थापनीयम्। एतादृशः भागः अद्यतन पाठे मया अध्याप्यते। अस्य पाठस्य मुख्याः अंशाः एवं वर्तन्ते। वस्तुतः साध्यत्वं निष्पाद्यत्वमेव इति एकः विषयः। घटं करोति इत्यादौ करोत्यादि पद समभिव्याहारे एव घटस्य साध्यत्वं प्रतीयते। स्वतस्तु सिद्धत्वेनैव घटस्य प्रतीतिः। शब्दशक्ति स्वाभाव्यात् क्रियायाः स्थूलरूपेण साध्यत्वेनैव प्रतीतिः। क्रियान्तराकांक्षेति साध्यत्वपरिष्कारे पचति भवति भुक्त्वा इत्यादौ क्रियायाः भुवः भुजश्च साध्यत्वेन प्रतीतिः न स्यात्। पत्यादिस्थले फूत्कारादि व्यापारः समूहघटकः फूत्कारत्वादि रूपेणैव वाच्यः। पचित्वादिकमेव शक्ततावच्छेदकं न तु धातुत्वं। भूतत्वादेः समुदाये एव अन्वयात् फूत्कारस्य अतीतत्वमात्रेण अपाक्षीतिति न प्रयोगापत्तिः। अस्त्यादीनाम् अर्थः सत्ता अनेककालस्थायिनीति कालगतपौर्वापर्येण क्रमवतीति तस्याः क्रियात्वमिति कृत्वा तद्वाचकत्वेन अस्त्यादीनां धातुत्वं। यद्वा सत्ताविषय व्यापारार्थकत्वेन अस्त्यादेः क्रियावाचकत्वनिबन्धन धातुत्वसिद्धिः। इदानीम् अस्य पाठस्य उपोद्घातः संक्षेपेण भवतां सौकर्याय मया उच्यते। वस्तुतः साध्यत्वं नाम निष्पाद्यत्वमेव इति नागेशोपाध्यायेन प्रतिपादितम्। साध्यत्वं नाम इतः प्राक् क्रियान्तराकांक्षा अनुत्थापकतावच्छेदक रूपम् इति इतः प्राग् उक्तं वर्तते। परन्तु इदानीं साध्यत्वं तथा नैव वक्तव्यं, किन्तु निष्पाद्यत्वरूपं वक्तव्यम् इति इदानीं ग्रन्थे प्रतिपाद्यते। तर्हि घटं करोति इत्यादौ घटादेरपि निष्पाद्यत्वम् उत्पाद्यमानत्वं प्रतीयते किल, तत्रापि साध्यत्वं स्यात् इत्युक्तौ तत्र करोत्यादि पद समभिव्याहारे एव घटस्य साध्यत्वं प्रतीयते। करोति पद सन्निधानेन घटस्य साध्यत्वं प्रतीयते। यदि करोति पद सान्निध्यं नास्ति चेत् स्वतस्तु घटस्य सिद्धत्वेनैव प्रतीतिः। सिद्धत्वेनैव प्रतीतिः घटस्य इत्युक्तौ सूक्ष्मरूपेण प्रतीतिः इति मन्तव्यं। यतः घटं करोति इत्यत्र घटस्य सिद्धत्वं कथम् इति शंका उदेति। इदानीं निष्पाद्यते इत्युक्तौ सत्कार्यवादमाश्रित्य
इयं रीतिः इति अस्माभिः मन्तव्यम्। तत्र मृदि घटः सूक्ष्मरूपेण वर्तते, वर्तमान एव मृदि सूक्ष्मरूपेण वर्तमान एव घटः तत्तत् प्रयत्नेन उद्बुध्यते, नाम उद्बुध्यते इति न, तत्र बहिः प्रकाशते, न तु असन्सन् नोत्पद्यते इति मन्तव्यम्। अत्रापि मृदि सूक्ष्मरूपेण वर्तमानः उत्पद्यते इति वयं वदामः। उत्पद्यते इत्युक्तौ बहिः प्रकाशते इति अभिप्रायः इति अस्माभिः ज्ञातव्यम्। एवञ्च स्वतस्तु सिद्धत्वेनैव प्रतीतिः इत्युक्तौ सूक्ष्मरूपेण प्रतीतिः इति अस्माभिः मन्तव्यम्। शब्दशक्तिस्वाभाव्यात् क्रियायाः स्थूलरूपेणैव नाम साध्यत्वेनैव प्रतीतिः इत्यपि अस्माभिः भावनीयं। कुतः इत्युक्तौ क्रियापि सूक्ष्मरूपेण प्रतीयते सत्कार्यवादे। अतः क्रियापि सूक्ष्मरूपेण प्रतीयते इत्युक्तौ तस्या अपि नाम क्रियाया अपि सिद्धत्वं कुतो न भवति इत्युक्तौ तस्याः सूक्ष्मरूपेण प्रतीतिः नास्ति, किन्तु स्थूलरूपेणैव प्रतीतिः इति अस्माभिः ज्ञातव्यम्। तत्र क्रियान्तराकाङ्क्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वम् इत्युक्तं किल, तस्मिन् साध्यत्वपरिष्कारे पचति भवति पचति भुक्त्वा इत्यादौ तत्र भूधातुना प्रतीयमाना या क्रिया तस्याः साध्यत्वेन प्रतीतिः न स्यात्। यतः भवति इत्युक्तौ कर्तृत्वेन रूपेण क्रियान्तरस्य आकाङ्क्षा अस्ति, पचति क्रियायाः आकाङ्क्षा अस्ति। कर्तृत्वेन रूपेण इत्युक्तौ इति किमर्थं मया उक्तं, ग्रन्थे उच्यते क्रियात्वेन रूपेण क्रियायाः आकाङ्क्षायाः अभावेपि कर्तृत्वेन रूपेण क्रियायाः आकाङ्क्षा वर्तते इति ग्रन्थे एव उक्तं वर्तते। एवमेव भुक्त्वा पचति इत्यत्रापि भुजधातुपात्तक्रियायाः आकाङ्क्षा पचिधातुपात्तक्रियया साकम् आकाङ्क्षा वर्तते। एवञ्च क्रियान्तराकाङ्क्षा अनुत्थापकतावच्छेदकरूपं तस्यां क्रियायां नास्ति इति कृत्वा तस्याः क्रियायाः साध्यत्वेन प्रतीतिः न स्यात् इति अयं विषयः। अपरः विषयः, पत्यादिस्थले फूत्कारादिः व्यापारः भासते इति अस्माभिः गतपाठ्यांशे ज्ञातं वर्तते। तत्र फूत्कारादिः व्यापारः यः समूहघटकः वर्तते सः फूत्कारत्वादिरूपेणैव वाच्यः इत्यपि अस्मिन् ग्रन्थे प्रतिपादितं वर्तते। तत्र पत्यादि धातुना फूत्कारादि व्यापारः प्रतीयते इत्युक्तं किल, तत्र पचि धातुः शक्तः इति अस्माभिः मन्तव्यं। तत्र शक्ततावच्छेदकं किम् इत्युक्तौ पचित्वादिकमेव शक्ततावच्छेदकं, न तु धातुत्वम् इत्यपि निरूपितम् अस्मिन् पाठ्यांशे। एवं भूतत्वादेः व्यापारफूत्कारादि व्यापारसमुदाये एव अन्वयात् फूत्कारस्य अतीतत्वमात्रेण अपाक्षीत् इति प्रयोगापत्तिः नास्ति इत्यपि प्रतिपादितं वर्तते। तत्र अस्त्यादीनाम् अर्थः सत्ता अनेककालस्थायिनी इति कृत्वा इति हेतोः तस्यां सत्तायां कालगतं पौर्वापर्यम् आरोपितम् इति कृत्वा कालगतपौर्वापर्येण क्रमः अस्ति, सत्तायामपि सद्रूपसत्तायामपि क्रमः अस्ति इति कृत्वा क्रमवती इति कृत्वा तस्याः नाम सत्ताया अपि क्रियात्वं वर्तते इति कृत्वा तादृशक्रियावाचकत्वेन अस्त्यादीनां धातुसंज्ञा वर्तते एव। यद्वा अस्त्यादीनां केवलसत्ता नार्थः, किन्तु सत्ताविषयव्यापारः अर्थः। अतः अस्त्यादेः क्रियावाचकत्वनिबन्धन धातुत्वसिद्धिः भवति। इतः प्राक् साध्यत्वं नाम किम् इति प्रश्ने सति क्रियान्तराकाङ्क्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वम् इत्युक्तम्। एकं वारं स्मारयामि। तत्र पचति गच्छति इत्यादौ क्रियान्तराकाङ्क्षा नास्ति। पचति इत्युक्तौ भवति वा भविष्यति वा एवं रीत्या संशयः आकाङ्क्षा नास्ति, किन्तु कः पचति इत्येव कारकस्य आकाङ्क्षा अस्ति।
क्रियान्तरस्य आकाङ्क्षा नास्ति। एवञ्च क्रियान्तराकाङ्क्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वं पचिधातुपात्तक्रियायां वर्तते। किन्तु पाकः इत्यत्र पाकः भवति वा भविष्यति वा अभूद्वा इति क्रियान्तराकाङ्क्षा वर्तते। अतः क्रियान्तराकाङ्क्षा उत्थापकतावच्छेदकरूपं सिद्धत्वमेव तत्र घञ् प्रत्यय वात्य क्रियायां वर्तते। अतः सिद्धावस्थापन्ना क्रिया तत्र भासते। अत्र सन्दर्भः आगतः इति कृत्वा अपरं विषयं वदामि। तत्र पाकः इत्यत्रापि पचिधातुना साध्यावस्थापन्नक्रिया बोध्यते किल। कुतः पाकः इत्यत्र साध्यावस्थापन्नक्रिया न बुध्यते, केवलं सिद्धावस्थापन्नक्रिया एव बुध्यते इत्युक्तौ इदं समाधानम्। अयि भोः, धातुना साध्यावस्थापन्नक्रिया बुध्यते, तत्र प्रत्ययेन घञ् प्रत्ययेन सिद्धावस्थापन्नक्रिया बुध्यते। तत्र प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यमिति कृत्वा तत्र प्रत्ययार्थस्य सिद्धावस्थापन्नक्रियाया एव प्राधान्यम्। अत एव पाकः इति पदश्रवणेन सिद्धावस्थापन्नक्रिया एव बुध्यते इति अस्माभिः ज्ञातव्यम्। एवं रीत्या क्रियान्तराकाङ्क्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वमिति, क्रियान्तराकाङ्क्षा उत्थापकतावच्छेदकरूपं सिद्धत्वमिति प्रतिपादितं वर्तते। वस्तुतः नागेशोपाध्यायाः एवम् अभिप्रयन्ति, साध्यत्वं नाम निष्पाद्यत्वमेव, नाम उत्पाद्यमानत्वमेव, न तु क्रियान्तराकाङ्क्षा अनुत्थापकतावच्छेदकरूपम् इति। अतः कृष्णं नमेच्छेत् सुखं यायात् इत्यादौ अव्याप्तिः नास्ति इति। तत्र कृष्णनमस्कारस्य एवं सुखप्राप्तेश्च परस्परम् आकाङ्क्षा इति संभाव्य परस्परम् अन्वयं वयं वदामः। नाम कृष्णनमस्कारहेतुका सुखप्राप्तिः इति वयं शाब्दबोधं वदामः। परन्तु तत्र नमेत् पदेन क्रियान्तरस्य आकाङ्क्षा एव नास्ति। यतः साध्यावस्थापन्ना क्रिया तत्र बुध्यते धातुना। साध्यत्वं नाम किं? क्रियान्तराकाङ्क्षा अनुत्थापकतावच्छेदकरूपम्। अतः क्रियान्तराकाङ्क्षा नास्ति इति कृत्वा कथं यायात् पदोपस्थाप्य क्रियया साकम् अन्वयः इति प्रश्नः वर्तते। परन्तु निष्पाद्यत्वम् इत्युक्तौ एतस्यां क्रियायां निष्पाद्यत्वं वर्तते इति कृत्वा तत्र न दोषः इति। तत्र इतः प्राक् चेत्पद सान्निध्येन क्रियान्तराकाङ्क्षा उत्थापनात् इति एकं समाधानम् उक्तं वर्तते। तत्र एवं वक्तव्यं, चेत्पद सान्निध्येन एतादृश वैजात्यं क्रियान्तराकाङ्क्षानुत्थापकतावच्छेदकरूपं यद्वैजात्यं तस्य अभावः वर्तते वा इति अस्माभिः आलोचनीयम्। अतः साध्यत्वं नाम निष्पाद्यत्वम् इत्येव वक्तव्यमिति नागेशोपाध्यायानाम् अभिप्रायः। तर्हि घटं करोति इत्यत्र घटस्यापि साध्यमानत्वेन उत्पाद्यमानत्वेन साध्यत्वं कुतो न भवति इत्युक्तौ तत्र करोत्यादि पदान्तर समभिव्याहारे एव घटस्य साध्यत्वं प्रतीयते। अन्यथा स्वतः घटः इत्युक्तौ सिद्धत्वेनैव घटस्य प्रतीतिः इति। अतः पदान्तर असमभिव्याहारे इति वयं वदामः। पदान्तर समभिव्याहारे एव साध्यत्व प्रतीते सद्भावात् न कोऽपि दोषः। स्थूलरूपस्य द्रव्यस्य सिद्धत्वं कथं भोः बाधितं किल इत्युक्तौ सिद्धत्वञ्च सूक्ष्मरूपेण बोध्यम् इति समाधानं। नाम तत्र सत्कार्यवादमाश्रित्य तत्र मृदि घटः सूक्ष्मरूपेणैव स्थितिः वर्तते, तस्यैव तत्तत् प्रयत्नेन बहिः आगमनं बहिः प्रकाशः इति सत्कार्यवादे। एवञ्च कारणे विद्यमानस्यैव बुद्ध्या विषयीकरणात् तस्य उत्पाद्यमानस्य घटस्य सिद्धत्वं
सूक्ष्मरूपेण अस्माभिः वक्तव्यम्। अत्रायं प्रश्नः उदेति, भवद्भिः किमुक्तं, घटादिः सूक्ष्मरूपेण प्रतीयते अतः सिद्धत्वं तत्र इति भवद्भिरुक्तं। यद्यपि क्रियापि द्रव्यवतु सूक्ष्मरूपेण एव प्रतीयते सत्कार्यवादे, तथापि शब्दशक्तिस्वाभाव्यात् क्रियायाः स्थूलरूपेण साध्यत्वेन एव प्रतीतिः। तत्र शब्दशक्तिस्वाभाव्यम् एवं वर्तते, घटादिद्रव्याणां सूक्ष्मरूपेण प्रतीतिः, क्रियायाः स्थूलरूपेण प्रतीतिः इति। भूवादिसूत्रे भाष्ये भाववचनो धातुः इति न्यासे भवतीति भावः इति तत्र यदि अर्थः आश्रियते तदानीं प्रातिपदिकानामपि प्राप्नोति नाम क्रियात्वं प्राप्नोति इति आक्षिप्य तत्र समाधानं किमुक्तं, भाव्यते यः सः भावः क्रिया चैव हि भाव्यते स्वभावसिद्धं तु द्रव्यम् इत्युक्तम्। यः भाव्यते सः भावः, परन्तु किं भाव्यते, क्रिया चैव हि भाव्यते इत्युक्त्वा स्वभावसिद्धं तु द्रव्यम् इत्युक्तम्। नाम स्वभावसिद्धम् इत्युक्तौ स्वभावेन शब्दशक्ति स्वभावेन सिद्धं सूक्ष्मरूपेण सिद्धावस्थमेव द्रव्यं द्रव्यशब्दवाच्यम् इति अक्षरार्थः। इदानीं साध्यत्वं नाम निष्पाद्यत्वं साध्यत्वम् इति प्रतिपादितं किल। क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वम् इति कल्पे दोषः प्रदर्श्यते। पचति भवति इत्यत्र भवति क्रियायाः साध्यत्वेन भानम् अस्माकम् इष्टं, परन्तु साध्यत्वेन भानं न स्यात्। तत्र भवति क्रियायाः पचति क्रियया साकम् आकांक्षा वर्तते। अतः क्रियान्तराकांक्षा उत्थापकतावच्छेदकरूपं सिद्धत्वमेव तत्र वर्तते। क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वं तत्र न भवेत्। तर्हि भवति क्रियायाः सिद्धत्वेन प्रतीतो को दोषः इत्युक्तौ कारकान्वय अनुपपत्तिः धातुत्व अनापत्तिश्च स्यात्। सिद्धत्वेन यदि भासते तर्हि कारकान्वयः न स्यात्। तत्र साध्यत्वेन प्रतीयमान क्रियायामेव तत्र कारकान्वयः इष्टः, धातुत्वम् इष्टम्। इदानीं यदि सिद्धत्वेन प्रतीयते चेत् भवति क्रियायाः सिद्धत्वेन प्रतीतिः स्यात् तर्हि कारकान्वयः न स्यात्, धातुत्वं च न स्यात्। एवमेव पचति भुक्त्वा इत्यादावपि भुजिक्रियायां पाकक्रियाकांक्षा दृश्यते। भुक्त्वा किं पचति इति। तत्र भुजिक्रियायां पाकक्रियाकांक्षा दर्शनात् तत्रापि क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वं भुजिक्रियायां नास्ति। अतः भुजिक्रियायाः साध्यत्वेन भानं न स्यात्। साध्यत्वेन भानाभावे को दोषः इत्युक्तौ पूर्वोक्त एव दोषः, कारकान्वयः न स्यात्। तस्यां नाम भुजिक्रियायां कारकान्वयः न स्यात्, धातुत्वं च न स्यात्। अतः साध्यत्वं नाम निष्पाद्यमानत्वम् इत्येव वक्तव्यम्। एवमेव साध्यत्वं निष्पाद्यत्वम् इत्युक्तत्वादेव कृष्णं न मेच्चेत् सुखं यायादित्यादावपि नामधातूपात्तक्रियायाः साध्यत्वेन प्रतीतिः घटते। अन्यथा किं भवति, नमेत् क्रियायाः यायात् क्रियायाश्च परस्पराकांक्षया परस्परम् अन्वयः अभिमतः। तत्र क्रियान्तराकांक्षाया एव सत्वात् क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपस्य अभावात् साध्यत्वेन प्रतीतिः न स्यात्। अथवा साध्यत्वेन यदि प्रतीतिः इति भवद्भिरुच्यते तर्हि आकांक्षायाः अभावात् न्यायात् क्रियया साकं नमेत् क्रियायाः कथम् अन्वयः स्यात्। कृष्णनमस्कारहेतुका सुखप्राप्तिः इति शाब्दबोधः कथं वा भवेत्। अतः क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकरूपं साध्यत्वमिति मास्तु, किन्तु साध्यत्वं नाम निष्पाद्यमानत्वमेव साध्यत्वमिति वक्तव्यमिति नागेशोपाध्यायानाम् अभिप्रायः।
अस्मिन् पक्षे निष्पाद्यमानत्वम् इति पक्षे हिरुगित्यादावपि न कापि अनुपपत्तिः इति प्रदर्श्यते। तत्र हिरुगित्यादेः वर्जनादेः अर्थस्य साध्यत्वेन भानं नास्ति इति कृत्वा न तत्र कारकान्वयापत्तिः इति न कोऽपि दोषः। एतावत्पर्यन्तं साध्यत्वं नाम निष्पाद्यत्वमिति प्रतिपादितं वर्तते। इदानीम् अपरः विषयः इदानीम् उच्यते नागेशोपाध्यायैः। तत्र इतः प्राक् अस्माभिः किमुक्तं, पत्यादिस्थले फूत्कारादिव्यापारः वाच्यः, फूत्कारादिव्यापारैः यः समूहः व्यापारसमुदायः सः धातुवाच्यः, तस्य क्रियात्वम् इति इतः प्राक् प्रतिपादितं वर्तते। इदानीम् अयं प्रश्नः, पत्यादिस्थले फूत्कारादिव्यापारः यः व्यापारसमुदायघटकः वर्तते, तस्य फूत्कारादिव्यापारस्य फूत्कारत्वेन रूपेण भानं वा उत व्यापारत्वेन अथवा क्रियात्वेन भानं वा इति प्रश्नः। इदं समाधानं फूत्कारादिव्यापारः फूत्कारत्वादिरूपेणैव वाच्यः इति वक्तव्यम् इति। अत एव देवदत्तः पचति इत्युक्ते सः फूत्कारादिमान् न वा इति सन्देहो न जायते। यदि क्रियात्वेन रूपेण अथवा व्यापारत्वेन रूपेण यदि फूत्कारादिः व्यापारः वाच्यः स्यात्, तर्हि क्रियात्वेन रूपेण फूत्कारनिश्चयेपि फूत्कारत्वेन रूपेण फूत्कारव्यापारस्य अनिश्चयात् सः फूत्कारादिमान् न वा इति संशयः स्यात्। देवदत्तः पचति इत्युक्तौ सः फूत्कारादिमान् न वा इति संशयः केषामपि न जायते, परन्तु सः संशयः जायेत। अतः पत्यादिस्थले फूत्कारादिव्यापारः फूत्कारत्वादिरूपेणैव वाच्यः, न तु व्यापारत्वेन रूपेण इति वक्तव्यम्। अयोः फूत्कारादिव्यापाराणां फूत्कारत्वादिरूपेण वाच्यत्वे धातोः नानार्थत्वं स्यात्, इष्टमेव। नानार्थत्वम् इष्टमेव। अयोः फूत्कारादिव्यापारः व्यापारत्वेनैव भासते इत्युक्तावपि धातोः नानार्थत्वं सिद्धं भोः। कथं? फलं व्यापारः उभयमर्थः। धातोः नानार्थत्वं तत्र वर्तते एव। इदानीं नूतनतया नानार्थत्वं नागतं। फूत्कारादिव्यापाराणां फूत्कारत्वादिरूपेण वाच्यत्वेपि नानार्थत्वम् इदानीम् आगतं वा? नागतं। तत्र फलव्यापारयोः धातुवाच्यत्वं यदा अङ्गीकृतं तदानीमेव नानार्थत्वं तत्र आगतम्। अतः फूत्कारादिव्यापाराणां फूत्कारत्वादिरूपेणैव वाच्यत्वम् अस्माभिः अङ्गीक्रियते, नानार्थत्वम् इष्टमेव। तत्र यदा यः वक्तृबुद्धिस्थः तदा सः वाच्यः इति ग्रन्थे वर्तते। नाम यदा यस्मिन् काले यः व्यापारः वक्तृबुद्धिस्थः भवति तदा तस्मिन् काले सः व्यापारः धातुवाच्यः। अत एव काष्ठानि पचन्ति इति रूपं सिद्धम्। तत्र पच धातुना काष्ठव्यापाराणां यदि विवक्षा तदा तादृशव्यापाराश्रयत्वेन कर्तृत्वम् अभिहिते कर्तरि प्रथम काष्ठानि पचन्ति इति रूपम्। यदि काष्ठगतव्यापाराणां धात्वर्थत्वविवक्षा नास्ति चेत् तर्हि काष्ठानां करणत्वम्, अतः काष्ठैः पचति इति प्रयोगसिद्धिः। अतः बहवः व्यापाराः धातुवाच्याः इत्यत्र न कोऽपि संशयः। ते सर्वेपि व्यापाराः तत्तद्धर्मेण, नाम उदाहरणार्थं फूत्कारः फूत्कारत्वेन रूपेण वाच्यः, अधिश्रयणम् अधिश्रयणत्वेन वाच्यम्, अधश्रयणम् अधश्रयणत्वेन वाच्यम्। एवं रीत्या तत्तद्व्यापाराणां फूत्कारादीनां तत्तद्व्यापाराणां फूत्कारत्वादिरूपेणैव
धातुवाच्यत्वम् इति सिद्धान्तः। इदानीं शक्ततावच्छेदकं किम् इति प्रश्नः। अयि भोः, उदाहरणार्थम् इदं वदामि। घटपदस्य घटे शक्तिः अस्माभिः उच्यते। तत्र घटः शक्यः, घटपदं शक्तं। तत्र शक्यतावच्छेदकं घटत्वं भवति, शक्ततावच्छेदकं तथा नास्ति। शक्यतावच्छेदकं घटत्वं भवति, शक्ततावच्छेदकं घटपदत्वं भवति। यतः शक्तं पदमिति कृत्वा। प्रकृते पचि धातोः फूत्कारादि व्यापारेषु शक्तिः इत्युक्तत्वात् शक्यतावच्छेदकं किम् इत्यत्र प्रश्नः नास्ति। यतः तत्तत् फूत्कारादि व्यापाराणां फूत्कारत्वादिरूपेण एव भानमिति कृत्वा फूत्कारत्वादिकं शक्यतावच्छेदकम्। इदानीं शक्तं पचि धातुः, शक्ततावच्छेदकं पचित्वं भवति वा धातुत्वं भवति वा इति प्रश्नः। समाधानं शक्ततावच्छेदकं पचित्वादिकमेव, धातुत्वं नास्ति। यतः अतिप्रसक्तत्वात्। अयि भोः, इदानीं गच्छति इति प्रयोगः, तत्र फूत्कारादि व्यापाराणां कुतो न प्रतीतिः स्यात्। यतः धातुत्वरूप शक्ततावच्छेदकधर्मं स्वीकृत्य धातुः तादृश धातुत्वविशिष्टः इत्युक्तौ गम्लुधातौ वर्तमानः यः धर्मः धातुत्वं, तादृश धातुत्वविशिष्टः इत्युक्तौ पचिरपि भवति। अतः गच्छति इत्यत्र फूत्कारादि व्यापारस्य प्रतीतिः कुतो न भवेत्। एवं तत्र पचति इत्यत्र संयोगानुकूलव्यापारस्य प्रतीतिः कुतो न भवेत्। एवं दोषः भवति। अतः शक्ततावच्छेदकं पचित्वमेवेति स्वीकर्तव्यं, न तु धातुत्वम् इति। अपरञ्च उच्यते धातुत्वाद्यजानतोऽपि बोधाच्च। धातुत्वधर्मं यो न जानाति तस्यापि पचति इत्यनेन बोधः जायते, परन्तु सः पचित्वं तु जानाति श्रवणात्, श्रूयमाणत्वात्। अतः पचित्वादिकं शक्ततावच्छेदकं न तु धातुत्वम् इति सिद्धान्तः। तत्र यावत् सिद्धम् असिद्धं वा इत्यादि हरिकारिकाभ्यामपि अयमेव अर्थः स्पष्टीक्रियते। एतावत्पर्यन्तं किं शक्ततावच्छेदकम् इत्युक्तौ पचित्वादिकमेव शक्ततावच्छेदकं, न तु धातुत्वम् इति प्रतिपादितं। परन्तु भूवादिसूत्रे शब्दकौस्तुभे भट्टोजी दीक्षितेन एवमुक्तं धातुत्वमेव शक्ततावच्छेदकम् इति। नाम धातुत्वेन रूपेण धातुमात्रस्य क्रियात्ववती शक्तिः, नाम क्रियात्ववत्यां क्रियायां धातुत्वेन धातुमात्रस्य शक्तिः, तत्तद्रूपेण च पचित्वादिरूपेण च तत्तद्रूपावच्छिन्न बोधकत्वं, नाम फूत्कारत्वादि धर्मावच्छिन्न बोधकत्वम् इति तेषाम् अभिप्रायः। नाम किमागतं तेषाम् अभिप्रायः एवं स्यात्। पचि धातौ धातुत्वं वर्तते, पचित्वमपि वर्तते। तत्र धातुत्वं शक्ततावच्छेदकं, नाम धातुत्वेन रूपेण धातुमात्रस्य कुत्र शक्तिः, नाम क्रियासामान्ये शक्तिः, क्रियात्ववती शक्तिः। तत्र अपरः धर्मः पचित्वं वर्तते किल, तादृशपचित्वादिरूपेण च पचेः कुत्र शक्तिः, नाम तत्तद्रूपावच्छिन्ने, नाम फूत्कारत्वाद्यवच्छिन्ने फूत्कारादिव्यापारे शक्तिः इति तेषाम् अभिप्रायः। परन्तु नागेशोपाध्यायैः भट्टोजीदीक्षितमतं खण्डितं। कथमिति चेत् तदानीं किं भवति, दीक्षितमते सर्वधातुभ्यः सर्वक्रियाबोधापत्तिः दोषः। नाम गम्यादिस्थले पत्यादिधातुबोध्य क्रियायाः बोधापत्तिः, पत्यादिस्थले गम्यादिधातुपात्त
धातुबोध्य क्रियायाः बोधापत्तिः तदेव उक्तं पत्यादि धातुस्थले गम्यादिवाच्य व्यापार विषयक बोधापत्तिः दोषः अयि भोः पत्यादि धातुस्थले पत्यादि समविव्याहार तत्क्रियाबोधे पत्यादि समविव्याहारः कारणमिति वयं वदामः अतः गम्यादिवाच्य व्यापार विषयक बोधापत्तिः नास्ति एवं गम्यादिस्थले गम्यादि समव्याहारः कारणमिति वयं वदामः अतः पत्यादि धातुबोध्य क्रियायाः बोधापत्तिः नास्ति अतः किं वदामः तत्तद् व्यापारबोधे पत्यादि समव्याहारस्य नियामकत्वम् इति वयं वदामः यदि दीक्षितैः उच्यते तदानीं गौरवं दोषः तत्र धातुत्वेन रूपेण धातुमात्रस्य क्रियात्ववति शक्तिः तत्तद्रूपेण तत्तद्रूपावच्छिन्ने शक्तिः एवं तत्तद्व्यापारबोधे पत्यादि समव्याहारः कारणम् इति एतावत् कल्पनायां गौरवं दोषः अपि च तादृशशक्तिग्रहस्य अदृष्टमात्रार्थत्वाच्च इति अपरः दोषः नाम धातुत्वं शक्यतावच्छेदकं नाम धातुत्वेन रूपेण धातुमात्रस्य क्रियासामान्ये शक्तिः इत्युक्तौ तादृशशक्तिग्रहः कुत्र उपयुज्यते शाब्दबोधे उपयुज्यते वा नोपयुज्यते अतः तादृशशक्तिग्रहः अदृष्टमात्रार्थः स्यात् अदृष्टार्थत्वमेव स्यात् तादृशशक्तिग्रहस्य अतः दीक्षितमतं न समीचीनम् एतावत्पर्यन्तं फूत्कारादीनां व्यापाराणां फूत्कारत्वादिरूपेण वाच्यत्वम् इति उक्तं परन्तु खण्डदेवाचार्यैः एवमुच्यते फूत्कारादीनां फूत्कारात्वादिरूपेण न वाच्यत्वं यतः फूत्कारादिकं विनापि चैत्रनिष्ठ क्रियान्तरमादाय पचतीति प्रयोगः उच्यते यदि फूत्कारादीनां फूत्कारत्वादिरूपेण वाच्यत्वं तत्र पचतीति प्रयोगः न स्यात् इति खण्डदेवाचार्याणां मतं परन्तु तथा नैव वक्तव्यम् फूत्कारत्वादिरूपेणैव फूत्कारादीनां वाच्यत्वं यतः फूत्कारे एव पचेः शक्तिः इति यस्य शक्तिग्रहः अस्ति न तु तदितर व्यापारे केवलं फूत्कारे एव पचधातोः शक्तिः इति यस्य शक्तिग्रहः अस्ति तस्य यदा फूत्कारव्यापारः तदानीमेव पचतीति प्रयोगः इष्टः व्यजनेन प्रज्वालनदशायां पचतीति प्रयोगः तस्य नेष्टः तस्य इत्युक्तौ फूत्कारे गृहीतशक्तिकस्य सः प्रयोगः नेष्टः अपि च व्यापारसामान्ये नाम क्रियात्वेन रूपेण क्रियासामान्ये शक्तिं स्वीकुर्वतां मीमांसकानां मतेपि खण्डदेवाचार्याणां मतेपि फूत्कारातिरिक्ते विक्लित्यनुकूलत्व अग्रहे नाम फूत्कारातिरिक्तव्यापारः विक्लित्यनुकूलत्वेन न ज्ञातः तदानीं व्यजनेन प्रज्वालनदशायां तेषामपि खण्डदेवाचार्याणामपि सः प्रयोगः पचतीति प्रयोगः नेष्ट एव अतः फूत्कारादिव्यापाराणां फूत्कारत्वादिरूपेणैव भानमिति वक्तव्यम् अयि भोः यदि फूत्कारादिव्यापाराणां फूत्कारत्वेन भानं यदा फूत्कारः अतीतः क्रियान्तरं तु वर्तन्ते अधिश्रयणादि क्रियान्तरं तु वर्तते अधिश्रयणाद्यधश्रयण अधिश्रयणम् अधश्रयणम् इत्यादि क्रियान्तरं वर्तते तत्र फूत्कारस्य अतीतत्वेन अपाक्षीतिति प्रयोगः कुतो न स्यात् इत्युक्तौ भूतत्वं केवलं तत्तद्व्यापारे नान्वेति किन्तु व्यापारसमुदाये एव अन्वेति यदा व्यापारसमुदायः नाम समस्तः व्यापारः भूतः स्यात् नाम अतीतः स्यात् तदानीमेव अपाक्षीतिति प्रयोगः इष्टः अतः केवलं फूत्कारस्य अतीतत्वमात्रेण अपाक्षीतिति प्रयोगापत्तिः नास्ति फूत्कारादिव्यापाराणां तत्तद्रूपेणैव भानं तेषां
धातोः तत्तद्रूपेण शक्तिः इति नाम फूत्कारत्वेन रूपेण फूत्कारादिषु पचिधातोः शक्तिः एवं रीत्या यद्युच्यते तर्हि यागः इच्छा ज्ञानं वा इति संशयः कथं भवति? यतः तत्तद्रूपेण शक्तिः इत्युक्तौ संशयः कथम् उदेति? इच्छात्वेन रूपेण ज्ञानत्वेन रूपेण इति तत्तद्रूपेण शक्तिस्वीकारे संशयस्य अवकाशः कुत्र अस्ति? वादिविप्रतिपत्तिर्न स्यात् इति दोषः वर्तते किल अन्यतरकोटिनिश्चयसत्वात्। तत्तद्रूपेण शक्तिः इत्युक्तौ तत्तद्रूपावच्छिन्नस्य निश्चयः वर्तते एव, अन्यतरकोटिनिश्चयः अस्ति। अतः संशयः कथं भवति इत्युक्तौ तन्न तत्तत्पुरुषीय तादृशबोधानुसारादेव तस्याः वादिविप्रतिपत्तेः उपपन्नत्वात् इति समाधानं। न ह्ययं संशयः। यदि संशयः स्यात् तेन एकस्य कोटिद्वय ज्ञानापेक्षा स्यात्। व्यापाराणां तत्तद्रूपेणैव भानम्, अतः यागः इच्छाज्ञानं वा इति या वादिविप्रतिपत्तिः अस्ति तत्तत्पुरुषीय तादृशबोधानुसारादेव तस्याः उपपत्तिः भवति। व्यापाराणां तत्तद्रूपेण वाच्यत्वे नाम फूत्कारत्वादिना वाच्यत्वे पाकानुकूलो व्यापारः, पाकानुकूला भावना, पाकानुकूला क्रिया इत्यादि प्रतीतयः कथम् उपपद्यन्ते? पाकानुकूलः फूत्कारः इत्यादि रूपेण प्रतीतिः स्यात् किल इत्युक्तौ तन्न धातूनाम् अनेकार्थत्वात् कदाचित् क्रियात्वेनापि बोधः उपपद्यते। अतः न कोऽपि दोषः। अत्र इयं शङ्का उदेति, अयि भोः अस्त्यादीनां धातुत्वं कथं सिद्ध्यति, धातुसंज्ञा कथं सिद्ध्यति? यतः तेषां सत्तामात्रवाचित्वं, सत्ता च फलं व्यापाररूपक्रियावाचकत्वाभावात् तेषां धातुसंज्ञा कथं सिद्ध्यति इति प्रश्नः। अत एव किं करोति व्यापार अवाचकत्वादेव किं करोति इति प्रश्ने पचति इति उत्तरं वा गच्छति इति उत्तरं वा लोके दृष्टम्, अस्ति इति उत्तरं न दृष्टं। किं करोति इत्युक्तौ अस्ति इति उत्तरं न दृष्टं। कुतः न दृष्टं? व्यापारवाचकत्वाभावादेव। तदेव उच्यते। अत एव किं करोति इति प्रश्ने अस्त्यादिभिः प्रतिवचनाभावोऽपि उपपद्यते इति। एवञ्च अस्त्यादीनां क्रियावाचकत्वाभावात् धातुसंज्ञा कथं सिद्ध्यति इति। तत्र इदं समाधानम्। अस्ति भवति विद्यतीनाम् अर्थः या सत्ता वर्तते सा सत्ता अनेककालस्थायिनी। एवञ्च अनेककालस्थायिनी इति कृत्वा कालगतं यत् पौर्वापर्यं तत् आरोपितं सत्तायाम्। अतः सत्तायामपि क्रमः सिद्धः। क्रमवत्वात् यथा पत्यादिधातुपात्तक्रियायां क्रमवत्वात् तस्य व्यापारस्य क्रियात्वम् एवमेव सत्तायामपि क्रमः सिद्धः इति कृत्वा क्रमवत्वात् सत्ताया अपि क्रियात्वम्। आत्मभूतः क्रमोऽप्यस्याः यत्रेदं कालदर्शनं पौर्वापर्यादिरूपेण प्रविभक्तमिव स्थितम् इति हरिकारिका। अस्याः सत्तायाः क्रमः आत्मभूतः स्वरूपभूतः नाम क्रमः अस्ति। यत्रेदं कालदर्शनं यत्र क्रियायां कालदर्शनं नाम हेलाराजव्याख्या कालगतपौर्वापर्यस्य तत्र आरोपः इति। अतः कालगतपौर्वापर्यस्य सत्तायाम् आरोपात् प्रविभक्तत्वात् नाम क्रमवत्वात् सत्ताया अपि क्रियात्वं सिद्धं। तस्याः क्रियायाः वाचकत्वेन अस्त्यादीनां धातुसंज्ञा अपि सिद्धा। यद्वा सत्ता विषय व्यापारः अर्थः
अस्यादेः। नाम यथा विक्लित्यनुकूलव्यापारः पचेरर्थः इत्युच्यते, एवं सत्ताविषयव्यापारः अस्यादेरर्थः। एवं रीत्या लौकिकं क्रियावाचकत्वमपि अस्यादीनां वर्तते इति पक्षः प्रदर्श्यते। इदानीं सत्ता नाम का इत्युक्तौ सत्ता च षष्ठात् भावविकारात् अनुस्यूतं यद्रूपं सत् इति प्रत्ययवेद्यं तत्। षड्भावविकाराः जायते, अस्ति, विपरिणमते, वर्धते, अपक्षीयते, विनश्यति इति। तत्र द्वितीय भावविकारादारभ्य अस्ति इति भावविकारादारभ्य अपक्षीयते इति पंचम भावविकारपर्यन्तं यद् अनुवर्तमानं यद्रूपं सद्रूपं सा सत्ता। तद्विषय व्यापारश्च कः? सत्ता विषय व्यापारः आत्मभरणमर्थः, स्वरूपधारणमर्थः। आत्मभरणं व्यापारः इत्युक्तौ आत्मन् पदस्य सत्तार्थः सत्ताभरणम्। एवं स्वरूपधारणम् इत्यत्र स्वरूपपदस्यापि सत्तार्थः सत्ताधारणम् इत्यर्थः। अतएव अस्ति इत्युक्तौ आत्मानं बिभर्ति इति प्रयोगोऽपि घटते। एवं रीत्या सत्ता विषय व्यापारार्थकत्वेन अस्त्यादीनां क्रियावाचकत्वनिबन्धन लौकिक धातुत्व सिद्धिरपि भवति इति समाधानम्।